हरिः ओम्। वंशी विभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। अथ श्रीमद्भागवते माहात्म्ये अथ द्वितीयोऽध्यायः। नारद उवाच वृथा खेदयसे बाले अहो चिन्तातुरा कथं श्रीकृष्णचरणाम्भोजं स्मर दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकश्मलात् पालिता गोपसुन्दर्यः स कृष्ण क्वापि नो गतः। त्वं तु भक्तिः प्रिया तस्य सततं प्राणतोऽधिका त्वया हुतस्तु भगवान् याति नीचगृहेष्वपि। सत्यादित्रियुगे बोध वैराग्यौ मुक्तिसाधकौ कलौ तु केवला भक्तिर्ब्रह्मसायुज्यकारिणी इति निश्चित्य चिद्रूपः षद्रूपां त्वां ससर्जः परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभां। बद्ध्वाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा त्वां तदाज्ञापयत् कृष्णो मद्भक्तान् पोषयेति च। अङ्गीकृतं त्वया तद्वै प्रसन्नो बुद्धहरिस्तदा मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकाविमौ। पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च भूमौ भक्तविपोषाय छायारूपं त्वया कृतं। मुक्तिज्ञानविरक्तिं च सह कृत्वा गता भुवि कृतादित्वा परस्यान्तं महानन्देन संस्थिता। कलौ मुक्तिक्षयं प्राप्ता आखण्डामयपीठिता त्वदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा। स्मृता स्मृता त्वयापि चात्रैव मुक्तिरायाति याति च पुत्रीकृत्य त्वयिमौ च पार्श्वे स्वस्यैव रक्षितौ। उपेक्षातः कलौ मन्दौ वृद्धौ जातौ सुतौ तव तथापि चिन्तां मुञ्चत्वम् उपायं चिन्तयाम्यहं। कलिनासदृशः कोऽपि युगो नास्ति वरानने तस्मिंस्त्वां स्थापयिष्यामि गेहे गेहे जने जने। अन्यधर्मास्तिरस्कृत्य पुरस्कृत्य महोत्सवान् तदा नाहं हरिर्दासो लोके त्वां न प्रवर्तये। त्वदन्विताश्च ये जीवा भविष्यन्ति कलाविह पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं। येषां चित्ते वसेद्भक्तिः सर्वदा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः। न प्रेतो न पिशाचो वा राक्षसो वासुरोऽपि वा भक्तियुक्तमनस्कानां स्मर्शनेन प्रभुर्भवेत्। न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा हरिर्साध्यते भक्त्या प्रमाणं तत्र गोपिकाः। नृणां जन्मसहस्रेण भक्तौ प्रीतिर्हि जायते कलौ भक्तिः कलौ भक्तिर्भक्त्या कृष्णः पुरस्थितः। भक्तिद्रोहकरा ये च ते सीदन्ति जगत्त्रये दुर्वासा दुःखमापन्नः पुरा भक्तविनिन्दकः। अलं व्रतैरलं तीर्थैरलं योगैरलं मखमैः अलं ज्ञानकथालापैर्भक्तिरेकीव मुक्तिदा। सूत उवाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्य सा सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत्। भक्तिरुवाच अहो नारदधन्योऽसि प्रीतिस्ते मयि निश्चला न कदाचिन्विन्मुञ्चामि चित्ते स्थास्यामि सर्वदा। कृपालुना त्वया साधो मद्बाधा ध्वंसिता क्षणात्
पुत्रयोश्चेतना नास्ति ततो बोधय बोधय। सूत उवाच तस्या वचः समाकर्ण्य कारुण्यं नारदो गतः तयोर्बोधनमारेभे कराग्रेण विमर्दयन् मुखं संयोज्य कर्णान्ते शब्दमुच्चैः समुच्चरन् ज्ञानप्रबुध्यतां शीघ्रं रे वैराग्यप्रबुध्यतां वेदवेदान्तघोषैश्च गीतापाठैर्मुहुर्मुहुः बोध्यमानौ तदा तेन कथं चिच्चोत्थितौ बलात् नेत्रैरनवलोकन्तौ जृम्भन्तौ शालवाबुभौ बकवत्पालितौ प्रायः शुष्ककाष्ठसमाङ्गकौ क्षुक्षामौ तौ निरीक्षैव पुनः स्वापपरायणौ ऋषिश्चिन्तापरो जातः किं विधेयं मयेति च अहो निद्रा कथं याति वृद्धत्वं च महत्तरं चिन्तयन्नीति गोविन्दं स्मारयामास भार्गव व्योमवाणी तदैवाभुं मारिषे खिद्यतामिति उद्यमः सफलस्तेयं भविष्यति न संशयः एतदर्थं तु सत्कर्म सुरर्षे त्वं समाचर तत्ते कर्माभिधास्यन्ति साधवस्साधुभूषणाः सत्कर्मणि कृते तस्मिन् सनिद्रावृद्धतानयोः गमिष्यति क्षणात् भक्तिः सर्वतः प्रसरिष्यति इत्याकाशवचः स्पष्टं तत्सर्वैरपि विश्रुतं नारदो विस्मयं लेभे नेदं ज्ञातमिति ब्रुवन् नारद उवाच अनयाकाशवाण्यापि गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत्तयोः भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योमभासया। सूत उवाच तत्त्वापि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं विनिष्क्रम्य पृष्ठन्मार्गे मुनीश्वरान् वृतान्तश्रूयते सर्वैः किञ्चिन्निश्चित्य नोच्यते असाध्यं केचन प्रोचुर्दुर्गेयमिति चापरे मूकीभूतास्तथान्ये तु कियन्तस्तु पलायिताः हाहाकारो महानासीत् त्रैलोक्ये विस्मयावहः वेदवेदान्तघोषैश्च गीतापाठैर्विबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठस्त्रिकं यदा उपायो नापरोऽस्तीति कर्णे कर्णे जपज्जनाः योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तु मित्रैरिह मानुषैः एवं ऋषिगणैः पृष्टैर्निर्णयोक्तं दुरासदम् ततश्चिन्तातुरस्सोऽथ पदरीवनमागतः तपश्चरामि चात्रेति तदर्थं कृतनिश्चयः तावद्ददर्श पुरतः सनकादिन्मुनीश्वरान् कोटिसूर्यसमाभासा नुवाच मुनिषत्तमः। नारद उवाच इदानीं भूरिभाग्येन भवद्भिः सङ्गमो भवत् कुमारा ब्रूवतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चाहायनसंयुक्ताः पूर्वेषामपि पूर्वजाः सदा वैकुण्ठनिलया हरिकीर्तनतत्पराः लीलामृतरसोन्मत्ताः कथामात्रैकजीविनः हरिशरणमेवं हि नित्यं येषां मुखे वचः अतः कालशमादिष्टा जरायुष्मान्न बाधते येषां भूभङ्गमात्रेण द्वारपालौ हरेः पुरा भूमौ निपतितौ सद्यो यत्कृपातः पुरं गतौ अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरैः अशरीरगिरोक्तं यत् किं साधनमुच्यताम् अनुष्ठेयं कथं तावद् प्रब्रुवन्तु सविस्तरं भक्तिज्ञानविरागाणां सुखम् उत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमाराऊचुः मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपायः सुखसाध्योऽत्र वर्तते पूर्व एव हि अहो नारदधन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानाम् अग्रणीयोर्गभास्करः त्वयि चित्रं न मन्तव्यं भक्त्यर्थमनुवर्तिनी
घटते कृष्णदासस्य भक्ते संस्थापना सदा ऋषिभिर्बहवो लोके पन्थानः प्रकटीकृताः श्रमसाध्याश्च सर्वे प्रायः स्वर्गफलप्रदाः वैकुण्ठसाधकः पन्थाः स तु गोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्मतमनिर्दिष्टं व्योमवाचा तु यत्पुरा तदुच्यते शृणुष्वाद्य स्थिरचित्तप्रसन्नधिः द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च ते तु कर्मविसूचकाः सत्कर्मसूचको नूनं ज्ञानयज्ञस्मृतो बुधैः श्रीमद्भागवतालापः शतुगीतसुखादिभिः भक्तिज्ञानविरागाणां तद्घोषेण बलं महत् व्रजिष्यति द्वयौ कष्टं सुखं भक्तेर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वनेः कलर्दोषा इमे सर्वे सिंहशब्दात्मका इव ज्ञानवैराग्यसंयुक्ता भक्तिप्रेमरसावह प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति नारद उवाच वेदवेदान्तघोषैश्च गीतापाठैः प्रबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठत्रिकं यदा श्रीमद्भागवतालापात् तत्कथं बोधमेष्यति तत्कथासु तु वेदार्थः श्लोके श्लोके पदे पदे छिन्दन्तु संशयं हेनं भवन्तो मोघदर्शनाः विलम्बो नात्र कर्तव्यः शरणागतवत्सलाः कुमाराऊचुः वेदोपनिषदां सारां जाता भागवती कथा अत्युत्तमा ततो भाति पृथक्भूता फलाकृतिः आमूलाग्रं रसस्तिष्ठन् नास्ते न स्वाद्यते यथा स भूयः सम्पृथग्भूतः फले विश्वमनोहरः यथा दुग्धे स्थितं सर्पिर्न स्वादायोपकल्पते पृथग्भूतं हि तत्कव्यं देवानां रसवर्धनम् इक्षूणामपि मध्यान्तं शर्करा व्याप्य तिष्ठति पृथग्भूता च सा मिष्ठा तदा भागवती कथा इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितं वेदान्तवेदशुष्णाते गीताया अपि कर्तरि परितापवती व्यासे मुह्यत्यज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुश्लोकसमन्वितं तदीयश्रवणात् सद्यो निर्बाधे बादरायणः तत्र ते विस्मयः केन यत प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनं नारद उवाच यद् दर्शनं च विनिहन्ति अशुभानि सद्यः श्रेयस्तनोतु भवदुःखवदार्दितानां निःशेषशेषमुखगीतकथैकपानाः प्रेमप्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन्मसमर्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमदान्धकार नाशं विधाय हि ततो दयते विवेकः। ॐ श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये कुमारनारदसंवादो नाम द्वितीयोत्सवः। कृष्णार्पणमस्तु। अथ तृतीयोऽध्याय। नारद उवाच ज्ञानयज्ञं करिष्यामि शुकशास्त्रकथोज्ज्वलं भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः कुत्र कार्यो मया यज्ञः स्थलं तद्वाच्यतामिह महिमा शुकशास्त्रस्य वक्तव्यो वेदपारगैः कियद्भिर्दिवसैः श्राव्या श्रीमद्भागवती कथा को विधिस्तत्र कर्तव्यो ममेदं ब्रूवतामितः कुमाराऊचुः
शृणु नारद वक्ष्यामो विनम्राय विवेकिने गङ्गाद्वारसमीपे तु तटमानन्दनामकं नाना ऋषिगणैर्जुष्टं देवसिद्ध्यनिषेवितं नानातरुलताकर्णं नवकोमलबालुकं रम्यमेकान्तदेशस्थं हेमपद्मसुषौरभं यत्समीपस्थजीवानां वैरं चेतसि न स्थितं ज्ञानयज्ञस्त्वया तत्र कर्तव्यो ह्यप्रयत्नतः अपूर्वरसरूपा च कथा तत्र भविष्यति पुरस्थं निर्बलं चैव जराजीर्णकलेवरं तद्वयं च पुरस्कृत्य भक्तिस्तत्रागमिष्यति यत्र भागवती वार्ता तत्र भक्त्यादिकं व्रजेत् कथाशब्दं समाकर्ण्य तत्रिकं तरुणायते। सूत उवाच एवमुक्त्वा कुमारास्ते नारदेन समं ततः गङ्गातटं समाजग्मुः कथापानाय सत्वराः यदा यातास्तटं ते तु तदा कोलाहलोऽप्यभूत् भुर्लोके देवलोके च ब्रह्मलोके तथैव च श्रीभागवतपीयूषपानाय रसलम्पटाः धावन्तोऽप्याययौ सर्वे प्रथमं ये च वैष्णवाः भृगुर्वसिष्ठश्च वनस्य गौतमो मेधातिथि देवलदेवरातौ रामस्तथा गादिसुतस्य शाकलो मृकण्डपुत्राद्रिजपिप्पलादाः योगेश्वरौ व्यासपराशरौ च छायासुको जाजलिजह्नुमुख्याः सर्वेऽप्यमी मुनिगणाः सह पुत्रशिष्याः स्वस्त्रीभिरीराययुतरतिप्रणयेन युक्ताः वेदान्तानि च वेदाश्च मन्त्रास्तन्त्राः समूर्तयः दशसप्तपुराणानि खट्शास्त्राणि तथा ययौ गङ्गाद्या सरितस्तत्र पुष्करादिसरांसि च क्षेत्राणि च दिशः सर्वा दण्डकादिवनानि च नागादयो ययुस्तत्र देवगन्धर्वदानवाः गुरुत्वास्तत्र नायातान् भृगुः सम्बोध्य चानयत् दीक्षिता नारदेनाथ दत्तमासनमुत्तमं कुमारा वन्दिताः सर्वै निषेदो कृष्णतत्पराः वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदस्थितः एकभागे ऋषिगणा तदन्यत्र दिवौकशः वेदोपनिषदोऽन्यत्र तीर्थान्यत्र स्त्रियोऽन्यतः जयशब्दो नमः शब्दो शङ्खशब्दस्तथैव च चूर्णलाजाप्रसूनानां निक्षेपस्सु महानभूत् विमानानि समारुह्य कियन्तो देवनायकाः कल्पवृक्षप्रसूनैस्तान् सर्वांस्तत्र समाकिरन्। सूत उवाच एवं तेष्वेकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यमुचरे स्पष्टं नारदाय महात्मने कुमाराऊचुः अथ ते वर्ण्यते स्माभिर्महिमा शुकशास्त्रजः यस्य श्रवणमात्रेण मुक्तिकर्तले स्थिता सदा सेव्या श्रीमद्भागवती कथा यस्याः श्रवणमात्रेण हरिश्चित्तं समाश्रयेत् ग्रन्थोऽष्टादशसाहस्रो 12 स्कन्धसंहितः परिच्छितसुखसंवादः शृणु भागवतं च तत् तावत् संसारचक्रेऽस्मिन् भ्रमते ज्ञानतः पुमान् यावत् कर्णगता नास्ति शुकशास्त्रकथाक्षणं किं श्रुतैः बहुभिर्शास्त्रैः पुराणैश्च भ्रमावहै एकं भागवतं शास्त्रं मुक्तिदानेन गर्जति कथा भागवतस्यापि नित्यं भवति यद् गृहे तद्गृहं तीर्थरूपं हि वसतां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च सुखशास्त्रकथायाश्च कलां नार्हन्ति षोडशीं तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधनाः यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरैः न गङ्गा न गया काशी पुष्करं न प्रयागकं सुखशास्त्रकथायाश्च फलेन समतां नयेत् श्लोकार्धं श्लोकपादं वा नित्यं भागवतोद्भवं पठस्व स्वमुखेनैव यदिच्छसि परां गतिं वेदादिवेदमाता च पौरुषं सुक्तमेव च
गायत्री भागवतं चैव द्वादशाक्षरम् एव च। द्वादशात्मा प्रयागस्य कालः संवत्सरात्मकः। ब्राह्मणाश्चाग्निहोत्रञ्च सुरभिर्द्वादशी तथा। तुलसी च वसन्तश्च पुरुषोत्तम एव च। एतेषां तत्त्वतः प्राज्ञैर्न पृथक् भावयिष्यते। यस्य भागवतं शास्त्रं वाचयेदर्धतो निशं जन्मकोटिकृतं पापं नश्यते नात्र संशयः। श्लोकार्धं श्लोकपादं वा पठेद्भागवतं च यः नित्यं पुण्यमवाप्नोति राजसूयाश्वमेधयोः। उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं। तुलसीपोषणं चैव धेनूनां सेवनं समम्। अन्तकाले च येनैव श्रूयते सुखशास्त्रवा प्रीत्या तस्यैव वैकुण्ठं गोविन्दोऽपि प्रयक्षति। हेमसिंहयुतं चैतत् वैष्णवाय ददाति च। कृष्णेन सह सायुज्यं स पुमान् लभते ध्रुवम्। आजन्ममात्रमपि येन सठेन किञ्चित् चित्रं विधाय शुकशास्त्रकथानपीता चाण्डालवच्चखरवद्वततेन नीतं मिथ्या स्वजन्म जननी जनिदुःखभाजा। जीवस्सवो निगदितः स तु पापकर्मा येन श्रुतं सुखकथा वचनं न किञ्चित्। धिक्तं नरं पशुसमं भुवि भाररूपमेवं वदन्ति दिवदेव समाजमुख्याः। दुर्लभैव कथा लोके श्रीमद्भागवतोद्भवा। कोटिजन्मसमुत्थेन पुण्येनैव तु लभ्यते। तेन योगनिधे धीमन् श्रोतव्या सा प्रयत्नतः। दिनानां नियमो नास्ति सर्वदा श्रवणं मतम्। सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मतम्। अशक्यत्वात् कलौ बोध्यो विशेषोऽत्र शुकाज्ञया। मनोवृत्तिजयस्यैव नियमाचरणं तथा। दीक्षा कर्तुम् अशक्यत्वात् सप्ताहश्रवणं मतम्। श्रद्धातः श्रवणे नित्यं मागे तावद्भियत्फलं। तत्फलं शुकदेवेन सप्ताहश्रवणे कृतं। मनसाज्ययाद्रोगात् पुंसां चैवायुषक्षयात् कलेर्दोषबहुत्वाच्च सप्ताहश्रवणं मतम्। यत्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं सप्ताहश्रवणे लभेत्। यज्ञात् गर्जति सप्ताहः सप्ताहो गर्जति व्रतात्। तपसो गर्जति प्रोच्चैस्तीर्थान् नृत्यं हि गर्जति। योगात् गर्जति सप्ताहो ध्यानात् ज्ञानाच्च गर्जति। किं ब्रूमो गर्जनं तस्य रे रे गर्जति गर्जति। शौनक उवाच साश्चर्यमेतकथितं कथानकं ज्ञानादिधर्मान् विगणय्य साम्प्रतं। निःश्रेयसे भागवतं पुराणं जातं कुतो योगविदादिसूचकं। सूत उवाच यदा कृष्णो धरां त्यक्त्वा स्वपदं गन्तुमुद्यतः एकादशं परिश्रुत्वा उद्धयो वाक्यमब्रवीत्। उद्धव उवाच त्वं तु यास्यति गोविन्द भक्तकार्यविधाय च। मच्चित्ते महती चिन्ता तां श्रुत्वा सुखमावह। आगतोऽयं कलिर्घोरो भविष्यन्ति पुनः खलाः। तत्सङ्गेनैव सन्तोऽपि गमिष्यन्तुग्रतां यदा। तदा भारवती भूमिर्गोरूपमेयं कमाश्रयेत्। अन्यो न दृश्यते त्राता त्वत्तः कमललोचन। अतः सत्सुदयां कृत्वा भक्तवत्सलमाव्रज। भक्तार्थं सगुणो जातो निराकारोऽपि चिन्मयः। त्वद्वियोगेन ते भक्ताः कथं स्थास्यति भूतले। निर्गुणोपासने कष्ट मतः किञ्चिद् विचारय। इत्युद्धववचः श्रुत्वा प्रभासेश्चिन्तयत् हरिः। भक्तावलम्बनार्थाय किं विधेयं मयेति च। स्वकीयं यद्भवत्तेजस् तच्च भागवते दधात्। तिरोधाय प्रविष्टोऽयं श्रीमद्भागवतार्णवम्। तेनेयं वाङ्मयी मूर्तिः प्रत्यक्षा वर्तते हरेः। सेवनाश्रवणात् पाठात् दर्शनात् पापनाशिनी। सप्ताहश्रवणं तेन
सर्वेभ्योऽप्यधिकं कृतं साधनानि तिरस्कृत्य कलौ धर्मोऽयमीरितः दुःखदारिद्र्यदौभाग्य पापप्रक्षालनाय च कामक्रोधजयार्थं हि कलौ धर्मोऽयमीरितः अन्यथा वैष्णवी माया देवैरपि सुतुस्त्यजा कथं त्याज्या भवेत् पुंभिः सप्ताहो तप्तः प्रकीर्तितः। सूत उवाच एवं नगाः श्रवणोर्धर्मे प्रकाश्यमाने ऋषभिः सभायाम् आश्चर्यमेकं समभूत्तदानीं तदुच्यते शृणुसौनकत्वं भक्तिसुतौ तौ तरणो गृहीत्वा प्रेमैकरूपा सहसा विरासीत् श्रीकृष्णगोविन्द हरे मुरारे नाथेति नामानि मुहुर्वदन्ति तां चागतां भागवतार्थभूषां सुचारुवेषां ददृशुश्च कथं प्रविष्टा कथमागतेयं मध्ये मुनीनामिति तर्कयन्तः ऊचुः कुमारा वचनं तदानीं कथार्थतो निष्पतिताधुनेयम् एवं गिरः सा ससुता निशम्य सनत्कुमारं निजगातनम्रा भक्तिरुवाच भवद्भिरद्यैव कृता पृष्टा कलिप्रणष्टापि कथारसेन क्वाहं तु तिष्ठाम्यधुना ब्रुवन्तु ब्राह्मा इदं तां गिरमुचिरेते भक्तेषु गोविन्दस्वरूपकर्त्री प्रेमैकधर्त्री भवरोगहन्त्री सा त्वं च तिष्ठस्व सुधैर्यसंश्रया निरन्तरं वैष्णवमानसानि ततोऽपि दोषा कलिजा इमे त्वां द्रष्टुं न शक्ताः प्रभवोऽपि लोके एवं तवाज्ञावसरेऽपि भक्तिस्तदा निखन्या हरिदासचित्ते सकलभुवनमध्ये निर्धनास्तेऽपि धन्या निवसति हृदयेषां श्रीहरे भक्तिरेका हरिरपि निजलोकं सर्वथा तो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनद्धः ब्रूमोद्यते किमधिकं महिमानमेवं ब्रह्मात्मकस्य भुवि भागवताभिधस्य यत् संश्रयान्निगदिते लभतेषु वक्ता श्रोतापि कृष्णसमता मलमन्यधर्मैः। हरिः ओम्। श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिकष्टनिवर्तनं नाम तृतीयोत्सवः। श्रीकृष्णार्पणमस्तु।